सर्वेभ्यः नमस्काराः। महतः प्रमोदस्य विषयः तद्विद्या संभाषा परिषद द्वारा आयुर्वेदम् उपलक्ष्य अन्ताराष्ट्रीयं सम्मेलनम् आयोजयति इति विदित्वा महान्तं हर्षं वयम् अनुभवामः। समाजस्य कल्याणाय, विश्वस्य कल्याणाय भारतस्य प्रमुखं योगदानं वर्तते आयुर्वेदः। आयुर्वेदः न केवलं शरीरस्य स्वास्थ्यम् अपि तु मानसिकस्वास्थ्यमपि कथं भवेत्, अपि च मानवानां परिसराणां च मध्ये कथं सेतुः भवेत् इति विषयं सम्यक् उपपादयति आयुर्वेदः। आयुर्वेदः समाजस्य कल्याणाय अपि च विश्वस्य कल्याणाय भारतस्य अपि च भारतज्ञानपरम्परायाः प्रमुखं योगदानं विद्यते। आयुर्वेदः मानसिकस्वास्थ्यमपि कथं वयं परिपालयितुं शक्नुमः, मानसिकस्वास्थ्यम् अपि च शारीरिकस्वास्थ्यं कथं भवेत् इति अस्माकं कृते बोधयते आयुर्वेदः। इमम् आयुर्वेदम् अधिकृत्य अन्ताराष्ट्रीयं सम्मेलनं तद्विद्या संभाषा परिषत् आयोजयति इति महान् प्रमोदः। अनेन सम्मेलनेन आयुर्वेदस्य नूतनविषयाः अपि च आयुर्वेदे विद्यमानाः नूतनविषयाः अस्मिन् सम्मेलने आविष्कृताः भवेयुः। नूतनविषयाः समाजस्य अपि च लोककल्याणाय च आविष्कृताः भवेयुः इति अहं विश्वसिमि। इदं च सम्मेलनं सम्पूर्णस्य आयुर्वेदस्य ये मुख्यविषयाः अपि च आयुर्वेदस्य ये च ग्रन्थाः, आयुर्वेदस्य प्रमुखाणां ग्रन्थानां याः टीकाः वर्तन्ते, तेषां ग्रन्थानां परामर्शः अस्मिन् सम्मेलने भवेत्। अपि च अनेन सम्मेलनेन आयुर्वेदस्य नूतनः मार्गः प्रशस्तः भवेत् इति अहं विश्वसिमि। अतः पुनः सर्वेषामपि आयोजकानां कृते पुनः अहं धन्यवादम् अपि च शुभाशंसनं च बिभर्मि। सर्वेषां च कृते अयं कार्यक्रमः मार्गदर्शकः स्यादिति अहं विश्वसिमि। सर्वेषां धन्यवादाः।